वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणोऽनिरुद्ध शेषाद्रिपदिरेव च धनार्दनापद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्त्रा जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णा केशवो गरुडध्वजः वराहो वामनोश्चैव नारायणा अदोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्रकारा पुरातनः रमानातो महीभर्ता भूधरः पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां पयकृत्ययनाशनः श्रीरामो रामभद्रश्च भवबन्दैकमोचनः भूतावासो गिरीवासः श्रीनिवास श्रियम्बतिः अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्व इतीदम् कीर्तनी कीर्तनीयस्य विष्णोरामिततेजसः त्रिकाले या पटे नित्यम् पापम् तस्य न विद्यते राजद्वारे पटेद्गोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्प पिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् बद्धो मुचेत बन्धनात् यद्यदिष्टतमं लोके तत् तं संशयः ऐश्वर्यं राजसम्मानं भुक्तिमुक्तिफलप्रदम् विष्णोर्लोकैकसोपानं सर्वैकनाशनम् सर्वैश्वर्यप्रदं नृणां सर्वमङ्गलकारकम् मायावीपरमानन्दं त्वण्ठ उत्तमम् स्वामीं पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रिसमं समंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समो देवो नाभूतो न ना भविष्यति एतेन सत्यवाक्येन सर्वार्तान् साधमाम्यहम्